भ्यो नमः हरि ओम। ओम गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम गणानां त्वा गणपादिज्ञो हवामहे प्रियाणां त्वा प्रियपादिज्ञो हवामहे निधीनां त्वा निधिपतिज्ञो हवामहे वसो मम प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी दादातु नः हर्यमनं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुज्ञो सरस्वतीज्ञो सवितारं च वाजिनं पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वासुः। ॐ अस्मन्नूर्जं पर्वातेषु श्रियाणामध्य ओषादिभ्यो वनस्पतिभ्यो अधिसम्भूतं पयाः तान्न इषमूर्जं धत्तमरुतः सज्ञोरराणा अस्मग्गुस्ते क्षुण्ण ईत ऊर्गियं विष्मस्तन्ते सुगृच्छतु इमामे अग्न इष्टागाधे नवः सन्त्वेका च दशा च दशा च शतं च शतं च सहस्रं च सहस्रं च युतं च युतं च नियुतं च नियुतं च अर्बुदं च न्यर्बुदं च समुद्रश्च मध्यं च अन्तश्च परार्धश्च एतामे अग्न इष्टागाधे नवः सन्तमुत्रामुष्मिल्लोके अर्धवस्थ अर्धावृधा अर्धुष्ठास्ता अर्धावृधाः घृतश्च्युतो मधुश्च्युतो विराजो नामाका मधुघा अच्छीयमाणाः समुद्रस्य त्वावाकयाग्ने पर्वयामसि पावको अस्मभ्यग्नो शिवो भावा हिमस्य त्वा जरायुणाग्ने पर्वयामसि पावको अस्मभ्यग्नो शिवो भावा उपस्मन्नुपावेतसे वातरनदीष्वा अग्ने पित्तमपामासि मण्डोकिताभिरागाहिसे मन्नो यज्ञं पावकवर्णग्नो शिवं क्रोधी अपामिदन्ययानग्नो समुद्रस्य निवेशानम् अन्याग्गुस्ते अस्मत्तापन्तु हेतयः पावको अस्मभ्यग्नो शिवो भावा अग्ने पावकरोजिषा मन्त्रया देवजिह्वया आदेवान् वच्ययच्छी च स नः पावकदी दिवोऽग्ने देवां इहावः उपायज्ञग्नो हविश्चानः पावकयायश्चितयन्त्या कृपाच्छामन्रुरुच उषसो न भानुना तूर्वन्नया मन्येतासस्य नोरनायो घृणेन तादृशानो अजराः नमस्ते हरासे सोजिषे नमस्ते अस्त्वच्चिषे अन्याग्गुस्ते अस्मत्तापन्तु हेतयः पावको अस्मभ्यग्नो शिवो भावा नृषदेवेलप्सुषदेवेड्बर्हिषदेवेड्वानसदेवेट् स्वर्विदेवेट् ये देवा देवानां यज्ञियानाग्नो संवत्सरेणमुपाभागमासाते आहुतादो हविषो यज्ञे अस्मिन् स्वयं पिबन्तु मधो नो घृतस्य ये देवा देवेष्वधिदेवत्वमायन्ये ब्रह्माणः पुर एतारो अस्य येभ्यो न अर्ते पवाते धाम किञ्चन न ते दिवो न पृथिव्या अधिस्नुषु प्राणदा आपानदा व्यानदा वर्चोदा वारिवोदाः अन्याग्गुस्ते अस्मत्तापन्तु हेतयः पावको अस्मभ्यग्नो शिवो भावा अग्निस्तिग्मेन सोजुषाया सद्विश्वन्यत्रिणम् अग्निर्नो वनुते रियं य इमा विश्वा भुवानानि जुष्व य इमा विश्वा भुवानानि जुह्वादृशिर्होतान्यसीदत्पितानाः स आशिषाद्रवेण मिच्छमानः प्रथमच्छदवारां आविवेश किग्गुस्वीदासीदधिष्ठानामारम्भानं कथमित्स्वित्कदासीत् यतो भूमिं जनयन् विश्वकर्मा विद्यामोन्नोन्महिना विश्वजच्छाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पाद् सम्बाहुभ्यां धमाधिसम्पदत्रैर्द्या वा भूमि जनयन् देव एकाः
किग्गुस्विद्वनङ्क उसवृक्षासयतो द्यावा पृथिवीनिष्ठदच्छुः मनीषिणो मनसा पृच्छते दुदद्यदध्यतिष्ठद्भुवानानि धारयन् याते धामानि परमानि यावमाया मध्यमा विश्वकर्मन्नुते मा शिक्षा सखिभ्यो हविषस्वधाव स्वयं याजस्व तन्वं वृधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम स नो विश्वानि हवानानि जोषद्विश्वचं भूरवासे साधुकर्मा विश्वाकर्मन्हविषा वावृधानः स्वयं याजस्व पृथिवीमुतद्यां मुह्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु विश्वाकर्मन्हविषा वर्धानेन त्रातारमिन्द्र मकृणोरयुध्यं तस्मै विधः समानमन्तपूर्वीरयमुग्रो विहव्यो यथा सात् चक्षुषः पितामना साहि धीरो घृतमेने अजनन्नं नामाने यदेदन्ता अदादृहन्त पूर्व आदिद्या वा पृथिवी अप्रथेतां विश्वकर्मा विमाना आद्व्यः आया धाता विधाता पारमोदसन्दृक् तेषामिष्टानि समिषामादन्ति यत्र सप्तर्षीन् पर एकामाहुः यो नः पिता जानिता यो विधाता धामानि वेद भुवानानि विश्वा यो देवानान्नामधा एका एव तज्ञोऽसं प्रश्नं भुवानायन्त्यन्या त आयाजन्तद्रवीणज्ञो समस्मार्षायः पूर्वे जरितारो न भूना असूर्ते सूर्ते रजासि निषत्ते ये भूतानि समकृण्वन्निमानि परो दिवा पर एना पृथिव्या परो देवेभिरसूरैर्यदस्ति कग्गुस्विद्गर्भं प्रथमं दध्रापो यत्र देवाः समपश्यन्त पूर्वे तमिद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पितं यस्मिन् विश्वानि भुवानानि तस्थुः न तं वीताथय इमा जजानान्यद्युष्माकमन्तारं बभूव नेहारेण प्रावृता जल्प्या च सुतृपावुक्थसाश्चरन्ति विश्वकर्माश्च जानिष्ठदेव आदित्यन्धर्वो अभवद्वितीयाः तृतीयः पिता जानितोषाधीनामपाङ्गर्भं व्याददात् पुरुत्रा हरि ओम्।